സർവത്ര ഗോവിന്ദനാമസങ്കീർത്തനം. ഗോവിന്ദ ഗോവിന്ദ. ദശകം 41. പൂതനാദേഹദാഹവും ശ്രീകൃഷ്ണലീലാഹ്ലാദവും. വ്രജേശ്വരः ശൗരിവചോ നിശമ്യ സമാവ്രജൻ അധ്വനിഭീതചേതാः നിഷ്പിഷ്ടനിശേഷതരും നിരീക്ഷ്യ കഞ്ചിത് പദാർത്ഥം ശരണം ഗതസ്ത്വാം നിശമ്യ ഗോപീവചനാദുദന്തം സർവേപി ഗോപാ ഭയവിസ്മയാന്ധാः त्वत्पादिदं घोरपिशाचदेहं देहुर्विदूरेदकुटारकृत्तम् त्वत्पीतपूतस्तनतः शरीरात् समुच्चलन् उच्चतरो हि धूमः शङ्कामदात् आगरव किमेष किं चान्दनो गौगुलबोधवेधी मदङ्गसङ्गस्य बलं न दूरे क्षणेन तावद् भवतामपि स्यात् इत्युल्लभन् वल्लभतल्लजेभ्यः त्वं पूतनाम् आतनुता सुगन्धीं चित्रं पिशाच्या न हतः कुमारः चित्रं पुरैवाकति शौरिनेधम् इति प्रशंसन् किल गोपलोको भवन्मुखालोकरसेन्यमाक्षीत् दिने दिनेद प्रतिवृद्धलक्ष्मीम् अक्षीणमाङ्गल्य शतो व्रजोऽयं भवन्निवासाद् अयि वासुदेवा प्रमोदसान्द्रपरितो विरेजे गृहेषु ते कोमलरूपः संहित कदा सङ्गोलिता कमन्यः वृत्तेषु कृत्येषु भवन्निरीक्षा समागतः प्रत्यहम् अत्यनन्दन् अहो कुमारो मयि दत्तदृष्टिः स्मितं कृतं मां प्रतिवत्सकेन एह्येहि माम् इत्युपसार्य पाणी त्वमीश किं किं न कृतं वधूभिः वबद्बहुस्पर्शन कौतुकेन करात्करं गोपवधूजनेन नीतस्त्वमाताम्रसरोजमाला व्यालम्बिलोलां वधुवाम् अलासीः निपाययन्ती स्तनमङ्गकं त्वां विलोकयन्ती वदनं हसन्ती दशां यशोदा कदमां न भेजे सतादृश पाहि हरे गदान्मां सर्वत्र गोविन्दनाम सङ्कीर्तनं गोविन्द गोविन्द।